ఆర్య శతకం 41వ శ్లోకం నుంచి బాధాకరీం భవాబ్ధేః ఆధారాద్యాంబుజేషు విచరంతీం ఆధారీకృతకాంచీం బోధామృతవీచిమేవ విమృశామః కలయామ్యంతః శశధరా कलयांकितमौलिममलचिद्वलयाम् अलयाम् आगमपीठीनिलयां वलयांकसुन्दरीमम्भाम् शर्वाधिपरमसाधक गुर्वाणीताय कामपीठजुषे सर्वाकृतये शोणिमा गर्वाय समर्प्यते हृदयम् समया सान्ध्यमयूखैः समया बुद्ध्या सदैव शीलितया उमया काञ्चीरतया समया लभ्यत किन्नु तादात्म्यम् जन्तोस्तव पदपूजना सन्तोषतरङ्गितस्य कामाक्षी बन्धो यदि भवति पुनः सिन्धोरम्भस्सु बम्भ्रमीति शिला कुण्डलिकुमारि कुटिले चण्डिचराचर सवित्रे चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी अभिधाकृतिर्भिधाकृतिः अचिदाकृतिरपि चिदाकृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वम् शिव शिव पश्यन्ति समं श्रीकामाक्षी कटाक्षितः पुरुषः विपिनं भवनममित्रं मित्रं लोष्टं च युवतिबिम्बोष्ठम् कामपरिपन्थि कामिनी कामेश्वरि कामपीठमध्यगते कामदुघा भवकमले कामकले कामकोटि कामाक्षी।